भूतानि पञ्च च एते शुभस्सेह कर्मणो नवसाक्षिणः। ॐ विष्णु विष्णुः विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुः राज्ञा प्रवृतमानस्य अद्य श्री ब्राह्मणो अहिनिद्वितीयोपरार्धे श्री श्वेतवाराह कल्पे वैवस्वतरे अष्टाविंशत्तमे युगे कलियुगे कलियुगं चरणे जम्बुद्वीपे भूलोके भरतखंडे भारतवर्षे आर्यावृतैकदेशान्तर्गतः ब्रह्मवृतैकदेशे पुण्यप्रदेशे अभिमुक्त वाराणसी क्षेत्रे आनंदवने महाश्मशाने गौरीमुखे त्रिकंटक विराजिते भागीरथ्याः उत्तरवाहिन्याः पश्चिमदिग्भागे बौद्धावतारे विक्रमशके प्रभवादिषष्ठे संवत्सराणां मध्ये पिंगलनामाब्ध संवत्सरे श्री सूर्ये उत्तरायणे वसंत ऋतौ महामंगलप्रदमासत्समे मासे शुभे चैत्रमासे शुभे कृष्णपक्षे अद्य चतुर्दश्यायां शुभपुण्यतिथौ शुक्रवासरान्वितायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभवेलायां सायंकालवेलायां भागीरथी तटेः शुभराशिष्यते श्रीचन्द्रे शुभराशिष्यते श्रीसूर्ये शुभराशिष्यते श्रीदेवगुरौ शेषग्रहेषु यथा धाराशिः स्थानस्थितेषु सत्सु एवमग्रह दुर्गणविशेषणशिष्टायां शुभपुण्यतिथौ अद्य पश्चित यजमानस्य स्वस्वनाम गोत्रः। मम आत्मनः सपत्नीकोऽहम् श्रुति स्मृति पुराणोक्तफलप्राप्तिकामः सर्वविधिकल्याण हेतवे भगवते भागीरथ्यै चरणकमलाभ्यां प्रीति प्राप्तये पूजनम् अर्चनम् आरातिक्यं च अहं करिष्ये सप्तब्राह्मणद्वारा कारयिष्ये। ॐ जजागतो धूरामुदैरितैवन्तादुसुस्वजतभैवैति दोराङ्गमञ्जोतिकाञ्जोतिरेकम्